ओम मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 56 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः आदौ तावत् तत्र सूत्रं पठितं सामन्त्रितम् इति। सामन्त्रितम् इत्यस्य सूत्रस्य अर्थः अस्माभिः पठितः। सम्बोधने या प्रथमा तदन्तम् आमन्त्रितसंज्ञं स्यात् इति। एवं किल तत्र नाम तदेव सम्बोधने विहिता भवति या प्रथमा विभक्तिः तस्याः च परिचयः अस्माकं भवत्येव इति कृत्वा नाम सामान्यप्रथमा एका भवति, सम्बोधनप्रथमा च अपरा भवति। अतः सम्बोधने या प्रथमा विहिता भवति तदन्तस्य केवलायाः प्रथमायाः एव तत्र एषा व्यवस्था न उच्यते। यतोहि विभक्तिः इति एकः विषयः भवति, विभक्त्यन्तत्वञ्च अपरः कश्चन विषयः भवति। अतः सम्बोधने या प्रथमा विहिता भवति तदन्तं यत् पदं भवति तस्य तत्र आमन्त्रितम् इति नाम भवति, अथवा इति काचित् संज्ञा तत्र पाणिनीये वाङ्मये तत्र कृता दृश्यते। समीचीनं। ततः अस्याः संज्ञायाः फलं किं, तदर्थम् अग्रिमं सूत्रम् अस्माभिः पठितम्। आमन्त्रितं पूर्वमविद्यमानवत् आमन्त्रितं पूर्वमविद्यमानवत् आमन्त्रितं पूर्वं तद् अविद्यमानवत् भवति, तद् नास्ति इति वदेव मन्यते। सम्यक् अर्थः स्पष्टः इति, नाम स्पष्टं नाम सूत्रेव सूत्रार्थः स्पष्टः वर्तते। अत्र किमपि अधिकं वक्तव्यमिति नास्ति। अनुवर्तनीयपदान्तराभावात् नाम पदम् अत्र किमपि अन्यत् अनुवर्तनीयम् इति नास्ति इति तत्र ग्रन्थकारस्य अभिप्रायः अस्माभिः लक्षितः। किञ्च सूत्रार्थः ज्ञातः। तत्र आमन्त्रितं यद्भवति वाक्ये पूर्वपदत्वेन यदि आमन्त्रितसंज्ञकं पदं भवति तर्हि तस्य अविद्यमानवद्भावः निपात्यते इति। वाक्ये एव तस्य पूर्वपदत्वं भवेत्, नाम आदिपदं तदेव भवेत् इति। ततः तत्र उदाहरणानि क्रमशः दृष्टानि। अग्ने तव देवास्मान् पाहि, अग्ने नय, अग्न इन्द्रवरुण इत्यादीनि तत्र उदाहरणानि दृष्टानि। एषु त्रिषु अपि उदाहरणेषु तत्र उक्तं यत् इह युष्मदस्मदोः आदेशः तिङन्तनिघातः आमन्त्रितनिघातश्च न इति उक्तम्। नाम तदेव अग्ने तव इत्यत्र अग्ने नाम तव इत्यस्य स्थाने ते इति आदेशः न भवति। कुतः? इतः पूर्वं किमपि नास्ति एव। ते इति आदेशेन यदि भाव्यं तर्हि पदात् परत्वं तस्य अपेक्षितम्। अग्ने इति अस्ति परन्तु तस्य तु अविद्यमानवद्भावः कृतः। एवमेव देव अस्मान् पाहि, तर्हि देव इति अविद्यमानवद्वर्तते तत्र। अतः अस्मान् इत्यस्य स्थाने नस् इति आदेशः न भवति। ततः अग्ने नय इत्यत्र तिङतिङः इत्यनेन तिङन्तस्य नय इत्यस्य अनुदात्तत्वं न भवति। एवं खलु? एवमेव अग्न इन्द्रवरुण इत्यत्र च नाम अग्न इत्यस्य अविद्यमानत्वात् इन्द्र इत्यस्य निघातत्वं न भवति। अग्न इन्द्र नाम इन्द्र इत्यस्य अविद्यमानत्वात् वरुण इत्यस्य निघातत्वं न भवति इति तत्र उक्तम्।
यतोहि अग्न इत्यस्य अविद्यमानत्वे सति इन्द्र इति प्रथमपदत्वम् आपद्यते, प्राप्नोति। परन्तु तदपि यदि वाक्यस्य आरम्भे आगतं, तदपि यदि आमन्त्रितसंज्ञकं, तर्हि तस्यापि अविद्यमानवत्वं भवति। अतः वरुण इत्यत्रापि निघातस्वरः नाम अनुदात्तत्वं न भवति इति तत्र पठितं। ततः सर्वदा रक्षदेव नः इत्यत्र तु नाम अत्र तर्हि नः इत्यत्र इति कथं श्रूयेते? यतोहि ततः पूर्वं तत्र देव इति अस्ति खलु आमन्त्रितसंज्ञकः पूर्वपदत्वेन इति वर्तते। सम्यक् एवं खलु वाक्यस्य प्रथममेव पदं पूर्वपदत्वेन अपेक्षितम् इति नास्ति खलु, मध्ये अपि भवितुमर्हन्ति। पूर्वपदानि तु मध्ये अपि कस्माच्चित् तेषां पूर्वत्वं वर्तते चेत् पूर्वपदत्वं लभ्यते एव खलु इति चेत् तत्र उक्तम्। इह तु देव इत्यस्मात् अविद्यमानवद्भावे अपि ततः प्राचीनं रक्ष इत्येतदाश्रित्य आदेशः। अस्तु, देव इति अविद्यमानवद्भावं प्राप्नुयात् नाम ततः पूर्वं रक्ष इति तु अस्ति एव किल। अतः रक्ष इत्येतद् आश्रित्य तत्र आदेशः प्रवर्तते इति तत्र उक्तम्। अग्रे उक्तम् एवम् इमं मे गङ्गे यमुने इति मन्त्रे यमुन इत्यादिभ्यः प्राचीनानाम् आमन्त्रितानाम् अविद्यमानवद्भावेऽपि मे शब्दम् एव आश्रित्य सर्वेषां निघातः। एषा पङ्क्तिः अस्माभिः पठ्यमाना वर्तते। तत्र एतां पङ्क्तिं तदेव व्याचक्षाणेन तत्र व्याख्यात्रा यदुक्तं यच्च तच्च अस्माभिः गतपाठस्य अन्ते श्रुतं, तत्र विमर्शः कृतः अथवा अन्ते तत्र स्पष्टीकरणं कृतं। तच्च एवम् आसीत्। पुनः पश्यामः। एवमिति कथयति गङ्गे च यमुने इमं मे गङ्गे यमुने इति मन्त्रे सर्वेषां निघातः इत्यन्वयः। अन्ते अन्ते तत्र अन्वयः भवति। सर्वेषां निघातः नाम सर्वेषाम् अनुदात्तत्वं भवति। आमन्त्रितस्य च इति अनुदात्तत्वम् इत्यर्थः। तत्र सर्वशब्दं विशिनष्टि यमुन इत्यादिभ्यः प्राचीनानामिति। यमुने इत्यतः प्राक्तनानां ते के? इमं मे गङ्गे इत्यादिना कथयति। इति आदिः येषाम् इति विग्रहः। मूले यदुक्तम् इत्यादिभ्यः नाम इति आदिः येषाम्। आदिना सरस्वती शुतुद्री इत्यनयोः ग्रहणं नाम अत्र मन्त्रे एव यमुने एतदनन्तरं सरस्वती इत्यपि वर्तते, शुतुद्री इत्यपि वर्तते, इत्यनयोः ग्रहणं तदगुणसंविज्ञानो बहुव्रीहिः भवति। नाम यमुने इत्यस्यापि तत्र अन्तर्भावः भवति इति भावः कथयति। ततः उक्तं यमुने सरस्वती शुतुद्रि इत्येतेषु एकैकस्मात् प्राचीनानां नाम मन्त्रे इतः अग्रे यमुने सरस्वती शुतुद्रि एवं रीत्या सन्ति। तत्र एकैकस्मात् प्राचीनानां गङ्गे यमुने सरस्वती इत्येतेषां सरस्वती इत्येतस्मात् पूर्वं गङ्गे यमुने इति वर्तेते। शुतुद्रि इत्येतस्मात् पूर्वं गङ्गे यमुने सरस्वती इति तिस्रः अपि वर्तन्ते अथवा त्रीणि अपि पदानि वर्तन्ते इमानि सामन्त्रितसंज्ञकानि। एवं खलु, यतोहि सर्वेषां पूर्वपदत्वमपि अस्ति एव। निघातः इत्यर्थः इति एतावान् विषयः अस्माभिः गते पाठे श्रुतः। अत्र इतोपि उच्यमानः अस्ति विषयः। मूले उक्तायाः च पङ्क्तेः पूर्णतया समन्वयनं च कर्तव्यं वर्तते। तद् वयम् अग्रे अधुना पठिष्यामः। तत्र इदानीं नाम एतावान् विषयः तत्र अस्माभिः हलन्तपुल्लिङ्गप्रकरणस्यास्य 56 पाठे पठितः।
अधुना तावत् अस्माकं क्रमे अत्र 57 पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्य भवति आरब्धः। समीचीनं। 57 अस्मिन् पाठे तत्र अग्रिमां पङ्क्तिम् अनुसरामः व्याख्याय। तत्र कथयति शुतुद्रिशब्दस्य तु अनुदात्तत्वं न इति अविवादम्। नाम तस्य शब्दस्य तु अनुदात्तत्वं न भवति। कुतो न भवति इति चेत् तस्य द्वितीयपादादिस्थत्वात्। नाम इमं मे गङ्गे यमुने सरस्वती, इमं मे गङ्गे यमुने सरस्वती, एतावता जगति छन्दः इत्यस्य, नाम जगति छन्दसः एकः पादः सम्पन्नो भवति। अतः द्वितीयपादस्य आरम्भः जायते शुतुद्रि इत्यस्मात् आरभ्य। अयं मन्त्रः क्वत्यः इति द्रष्टव्यं, कस्मिन् वेदे इति। अस्तु, कथयति तस्य द्वितीयपादादिस्थत्वात्। यतोहि सर्वं किम् उक्तं तत्र अनुदात्तं सर्वमपादादौ इति अधिकारः कृतः वर्तते खलु। अतः कथयति नाम अपादादौ इत्यस्य अत्रापि सम्बन्धः वर्तते, अतः एव इदं खलु उच्यमानं वर्तते। भवतु, अग्रे कथयति आमन्त्रितस्य च इत्यत्र तदेव कथयन्नस्ति। आमन्त्रितस्य च इत्यत्र पदात् अनुदात्तं सर्वमपादादौ इत्यनुवृत्तेः। अतः पादस्य आरम्भे विद्यमानः आमन्त्रितसंज्ञा कोऽपि तर्हि न स्यात्। एवं किल। तर्हि पूर्वयानि उदाहरणानि दृष्टानि तानि कथम्? अग्ने तव देवास्मान् पाहि, तानि पदस्य आरम्भस्थानि एव पदानि स्युः इति तु न स्यात् किल। अतः ते मन्त्राः द्रष्टव्याः। न स्यात् अन्यथा नाम आमन्त्रितसंज्ञैव न स्यात्। अतः विचिन्त्यैव तानि उदाहरणानि स्वीकृतानि स्युः ग्रन्थकारेण। एवं किल। अग्रे कथयति, किं कथयति? इमं मे इच्चिरचो, नाम इमं मे इति ऋचः जगति छन्दस्कतया सरस्वती इत्यन्तप्रथमपादस्य द्वादशाक्षरस्य समाप्तेः। तदुक्तमेव। इमं मे इत्यस्य इ इत्यतः आरभ्य सरस्वती इत्यस्य इ एतावत् पर्यन्तं 12 स्वराक्षराणि परिसम्पन्नानि भवन्ति, पादः सम्पन्नो भवति। अतः तत्र शुतुद्रि इत्यत्र तु तत्र आमन्त्रितत्वं वा अनुदात्तत्वं वा न भवति इति। पादादित्वात् अपादादित्वमेव तत्र अपेक्षितम् इति भावः। सम्यक्। अग्रे कथयति ननु गङ्गे इत्यस्य अनुदात्तत्वम् उचितम्। एवं खलु। इमं मे गङ्गे यमुने सरस्वती इत्यत्र अनुदात्तत्वम् उचितं। कथयति तस्य मे इति पदात् परत्वात्। यतोहि मे इत्यस्मात् परतः तस्य परत्वं वर्तते। अग्रे उच्यते यमुने सरस्वती इत्यनयोः तु न अनुदात्तत्वसम्भवः। तयोः तु अनुदात्तत्वं न स्यात्। कुतः? ततः प्राचीनयोः गङ्गे यमुने इत्यनयोः, प्राचीनयोः नाम प्राक्तनयोः, गङ्गे यमुने इत्यनयोः अविद्यमानवत्वेन, नाम तदेव केन आमन्त्रितं पूर्वमविद्यमानवत् इत्यनेन अविद्यमानवत्वम् अस्ति। कथयति पदात् परत्वाभावात्।
नाम पदार्थपरत्वाभावः अस्ति, न जायते, पदार्थपरत्वं न लभ्यते इत्यत आह किमाह आमन्त्रितानाम् अविद्यमानवद्भावे अपि मे शब्दमेव आश्रित्य, तत्र उक्तं खलु। नाम इत्यादिभ्यः प्राचीनानां नाम प्राक्तनानां मूले पश्यन्तु, आमन्त्रितानाम् अविद्यमानवद्भावे अपि मे शब्दमेव आश्रित्य सर्वेषां निघातः एकः मे इति अस्ति चेत् पर्याप्तः। तस्य तु आमन्त्रितसंज्ञा नास्ति चेत् तस्य तत्र तन्नाम पूर्वान्तवद्भावोऽपि क्षन्तव्यः अविद्यमानवद्भावोऽपि न भवति किल, एवं खलु। सर्वेषां निघातः भवति। कथयति अग्रे, आमन्त्रितानां मध्ये गङ्गे यमुने इत्यनयोः अविद्यमानवद्भावे अपि इति योजनीयम् इति। नाम मूले वाक्ये आमन्त्रितानां मध्ये गङ्गे यमुने इत्यनयोः विद्यमानवद्भावे अपि इति वाक्ये योजनीयं, ततः वाक्यस्य स्पष्टीकरणं भविष्यति। कथयति एवञ्च इत्यादिभ्यः इति सर्वेषाम् इति च बहुवचनम् अनुपपन्नम् इति अपास्तम्। नाम सूत्रे इत्यादिभ्यः इति कथं वा बहुवचनमुच्यते, सर्वेषाम् इति कथं वा बहुवचनमुच्यते चेत् तत्र व्याख्यानं कर्तव्यं भोः। तत्र वस्तुतः तत्र बहुवचनप्रयोगसामर्थ्यादेव ज्ञायते यत् यमुने इत्यादिभ्यः प्राचीनानाम् आमन्त्रितानां मध्ये गङ्गे यमुने इत्यनयोः अविद्यमानवद्भावे अपि मे शब्दमेव आश्रित्य सर्वेषां निघातः, नाम सर्वेषामपि निघातः भवितुमर्हति इति, अनुदात्तस्वरत्वं भवितुमर्हति इति। एवं खलु, केन आमन्त्रितस्य च इत्यनेन। कथयति क्वचित् पुस्तकेषु यमुने इत्यादि प्राचीनामन्त्रित अविद्यमानवद्भावे अपि इति पाठः दृश्यते। कथं पाठः दृश्यते, यमुन इत्यादि यमुन इत्यादि प्राचीनामन्त्रित अविद्यमानवद्भावे अपि इति पाठः दृश्यते। तत्र कथयति तत्र आदिना सरस्वती इत्येतदुच्यते। नाम तथा पाठः क्रियतां तदापि सङ्गतिः भविष्यति। तथा चेत् आदि इत्यनेन सरस्वती इति उच्यते तत्र इति भावः। कथयति यमुने सरस्वती इत्याभ्यां प्राचीनयोः आमन्त्रितयोः अविद्यमानवद्भावे अपि इति सुगममेव। एवं रीत्या अत्र अर्थकरणं सरलम् एव। यमुने सरस्वती इत्याभ्यां प्राचीनयोः आमन्त्रितयोः अविद्यमानवद्भावे अपि, अर्थात् मे इति एतस्मात् परत्वात् अथवा मे इति शब्दमाश्रित्य सर्वेषामपि निघातः भवति। नाम एवं रीत्या पाठभेदः दृश्यमानः अस्ति इति, तर्हि अपि तत्र सिद्धान्तसङ्गतिः अथवा या विवक्षा वर्तते ग्रन्थकारस्य, यत् सर्वेषामत्र मे शब्दमेव आश्रित्य निघातत्वं भवति, नाम अनुदात्तत्वं भवति, सः विषयः अत्र स्पष्टः भवति इति भावः। कथयति अयञ्च निघातः पदकाले स्पष्टं श्रूयते। नाम पदकाले पदसमये एषः निघातः सम्यक् नाम स्पष्टतया श्रूयते इति भावः। एवं खलु। ततः तत्र एतावान् विशेषः एव अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र प्रविशामः। अग्रिमं च सूत्रम् अत्र भवति एवं। साक्षात्
तत्र आमन्त्रितं पूर्वं विद्यमानवत् इति सूत्रात् समनन्तरं विद्यमानं सूत्रमेव वर्तते. कथं? नामन्त्रिते समानाधिकरणे सामान्यवचनं, पुनः वदामि, नामन्त्रिते समानाधिकरणे, क्षन्तव्यः, पुनः वदामि, नामन्त्रिते समानाधिकरणे सामान्यवचनम् इत्यस्ति. सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः. नामन्त्रिते, ततः अपि पूर्वं पदं वर्तते न इति, तत् अव्ययं भवति. आमन्त्रिते इति सप्तम्यन्तं पदं भवति. आमन्त्रित इति शब्दस्य सप्तमी विभक्तेः एकवचने. समानाधिकरणे इति अपि तत्र सप्तम्यन्तं भवति. सामान्यवचनम् इति प्रथमान्तं भवति. समानाधिकरणं यस्य तत् समानाधिकरणं, तस्मिन् समानाधिकरणे बहुव्रीहि समासो भवति. सामान्यस्य वचनं सामान्यवचनम् इति षष्ठी समासः भवति. पदस्य पदादित्यादयः अधिकाराः अनुवर्तन्ते आमन्त्रितं पूर्वं विद्यमानवत् इति समग्रमपि सूत्रम् अत्र अनुवर्तते. पश्यामः व्याख्याता किं कथयति. आमन्त्रितम् अविद्यमानवत् इति अनुवर्तते. नाम इदं समग्रमपि सूत्रम् अत्र अनुवृत्त्या आयाति, अनुवृत्त्या लभ्यते इति भावः. कथयति, सामान्यवचनम् इत्यनेन विशेष्यसमर्पकः शब्दः विवक्षितः. एवं खलु, विशेष्यम् एकं पदं, नाम विशेष्यपदं, विशेषणपदं, विशेषणं तु इतर व्यावर्तकत्वं भजते, विशेष्यं यस्य विशेषता उच्यते. प्रकृते सामान्यवचनम् इत्यनेन विशेष्यम् एव विवक्षितं वर्तते. विशेष्यसमर्पकः कश्चन शब्दः, सः अत्र सामान्यवचनम् इत्यनेन विवक्षितः वर्तते इति भावः. कथयति, विशेष्यस्य विशेषणापेक्षया सामान्यरूपत्वात्. विशेष्यं यद् भवति तद् विशेषणापेक्षया सर्वदापि सामान्यत्वं भजते. सामान्ये विशेषः कश्चन, अथवा विशेष्यस्य विशेषणत्वं यद् भवति तत्र विशेषः कश्चन भवति इति भावः. अपि च विशेषणस्य विशेषणापेक्षया सर्वदापि सामान्यरूपत्वं भवति. विशेषरूपत्वं तु विशेषणस्य एव भवति इति. तेन च विशेषणम् आक्षिप्यते. नाम सामान्यवचनम् इति विशेष्यपरकं यदि अत्र लब्धं, विशेष्यसमर्पकः शब्दः, सामान्यवचनम् इत्यनेन विशेष्यसमर्पकः कश्चन शब्दः लब्धः यदि, तर्हि विशेषणम् अपि अत्र आक्षेपात् लभ्यते. विशेष्यचर्चा यत्र तत्र विशेषणचर्चा अपि भवत्येव, अथवा विशेषणचर्चा यत्र तत्र विशेष्यचर्चा अपि उपतिष्ठते एव आक्षेपात्. एवं खलु. अग्रे कथयति, किं कथयति चेत्, समानाधिकरणे इति तत्र अन्वेति. क्व? विशेषणे. इतोपि विस्तरेण सूत्रार्थं दृष्ट्वैव ज्ञास्यते. कथयति, समानम् अधिकरणं यस्य इति विग्रहः. आम्, विशेषविशेषणयोः इदम् उपतिष्ठते. किं? समानाधिकरणे. कथयति, समानशब्दः एकत्वपरः. एवं खलु. कथयति, विशेष्यबोधकशब्देन अभेदसंसर्गेण एकार्थवृत्तित्वं विवक्षितम् इति आशयेन आह. नाम समानाधिकरणं किं? तस्य लक्षणमुच्यमानं वर्तते. विशेष्यबोधकशब्देन अभेदसंसर्गेण एकार्थवृत्तित्वं कस्य? विशेषणस्य. नाम विशेष्यबोधकशब्दः यः वर्तते, नीलः घटः इत्यादौ घटः इति, घट इति अभेदेन संसर्गेण, नाम अभेदेन सम्बन्धेन अथवा अभेदेन अन्वयेन, नाम भेदः न भवति अन्वये, एकार्थवृत्तित्वं, नाम एकः
अर्थः वृत्तिः अथवा एकस्मिन्नेव अर्थे वृत्तिः ययोः तादृश्योः एकार्थवृत्त्योः भावः एकार्थवृत्तित्वं प्रकृते विवक्षितं वर्तते। नाम उभाभ्यां कस्यचित् एकस्य एव अर्थस्य उभाभ्यां काभ्यां विशेष्यविशेषणाभ्यां कस्यचित् एकस्य एव अर्थस्य तत्र बोधः जायमानः स्यात् एवं खलु इति विवक्षितम् इति नाम केन पदेन इदं विवक्षितमस्ति समानाधिकरणेन समानाधिकरण इति पदेन समानाधिकरणे इति सप्तम्यन्तं यदुक्तं वर्तते तेन नामन्त्रितं समानाधिकरणे सामान्यवचनम् इत्यत्र समानाधिकरणे इति यदुक्तं तेन समानाधिकरणविषये अग्रेपि समासेष्वपि प्रचुरतया अस्माभिः श्रोष्यते प्रकृतेपि उदाहरणानां यदा अस्माभिः सिद्धीकरिष्यते किल ततः अनन्तरं यदि पुनः भवन्तः अथवा वयं सूत्रं सूत्रार्थः व्याख्यायां च ये विचाराः सूत्रार्थकरणात् पूर्वमुक्ताः तान् यदि एकवारं पठामः पुनः ते विषयाः अथवा क्वचित् संशयः यदि भवति सः संशयः अपगतः भवति किं समानाधिकरणम् इति वस्तुतः अत्रैव स्पष्टीकरणं कर्तव्यम् अभेदेन संसर्गेण एकार्थवृत्तित्वं समानाधिकरणं तद् अत्रत्यानि उदाहरणानि दृष्ट्वा इतोपि एतं विषयं भवन्तः स्पष्टं कर्तुं शक्ष्यन्ति सम्यक् तत्र उच्यते विशेष्यम् इत्यादिना नाम सूत्रार्थः उच्यते मूले द्रष्टव्यम् विशेष्यं समानाधिकरणे विशेषणे आमन्त्रिते परे नाम विशेष्य समर्पकः कश्चन शब्दः वर्तते तस्मात् परतः यदा तस्य विशेष्यस्य समानाधिकरणं विशेषणम् आमन्त्रितसंज्ञकं च यदा परतः भवति आमन्त्रिते परे न अविद्यमानवत् स्यात् एवं खलु नाम अविद्यमानवत् भावः तत्र न भवति इति भावः एवं खलु समानाधिकरणं नाम समानविभक्तिकत्वम् इत्यपि वक्तुं शक्यते सामान्येन सरलतया प्रथमे स्तरे अतः नाम समानाधिकरण आमन्त्रितसंज्ञकपदं यद् वर्तते तद् यदा परतः भवति तदा ततः पूर्वम् आमन्त्रितसंज्ञकं नाम आमन्त्रितं यत् सामान्यवचनं भवति तस्य अविद्यमानवद्भावो न भवति एवमेव उक्तं खलु विशेष्यं समानाधिकरणे विशेषणे विशेष्यपदं यद् वर्तते तद् समानाधिकरणे विशेषणे आमन्त्रिते परे आमन्त्रितसंज्ञा अपि तस्य स्यात् न अविद्यमानवत् नाम तद् विशेष्यपदं यद् वर्तते तद् अविद्यमानवत् न भवति नाम विद्यमानवदेव भवति तर्हि प्रकृते विशेष्यपदमपि आमन्त्रितसंज्ञकमेव अस्ति इति स्मरन्तु तत् कथमस्ति तद् उदाहरणे स्फुटीभविष्यति विशेष्य विशेषणं विशेष्यश्च विशेषणपदं विशेष्यपदं च उभयम् अपि अत्र आमन्त्रितसंज्ञकम् अस्ति उदाहरणे स्फुटीभविष्यति व्याख्याता इङ्गितं करोति हे दयालो इति मूले उक्तं खलु हे दयालो नः पाहि कथयति अत्र दयालो इति समानाधिकरणविशेषणे परे समानविभक्तिकं विशेषणं परतः वर्तते कस्य विशेषणमिदं हरे इत्यस्य कथयति हरिशब्दः न अविद्यमानवत् नाम गतसूत्रेण तस्य अविद्यमानवत् भावः प्राप्तः एतेन निषेधः कृतः हरे इति च सामन्त्रितम् इत्यनेन आमन्त्रितसंज्ञकोऽपि वर्तते वा न वा अतः हरिशब्दः यः वर्तते सः अविद्यमानवत् न भवति विद्यमानवदेव भवति तेन किं ततः किं तदेव कथयति ततश्च दयालो इत्यस्य अविद्यमानवत्वे अपि नाम दयालो इत्यस्य अविद्यमानवत्वमस्ति चेदपि
हरे इति पदात् नाम दयालो इति विशेषणस्य तु अविद्यमानवत्वस्य अभावः प्रकृतसूत्रेण नोच्यते। अतः तस्य तु आमन्त्रितं पूर्वं विद्यमानवत् इत्यनेन अविद्यमानवत्वम् अस्ति एव। प्रकृतिविशेष्यभूतः यः शब्दः अथवा यत् पदं हरे इति तस्य एव अविद्यमानवत्वस्य निषेधः उच्यते। तर्हि मध्ये दयालु इति नास्ति चेदपि कथयति हरे इति पदात् परत्वात् नाम हरे इति तु विद्यमानवत् एव वर्तते, अविद्यमानवत्वं नास्ति तस्य। अतः हरे इत्यस्मात् परतः नः अथवा अस्मान् इति लभ्यते। कथयति परत्वात् नसादेश इति भावः। एवं खलु नस् इति आदेशः भवति। किं तद् सूत्रं? ते मया एकवचनस्य त्वामो द्वितीयायाः वस्नसौ बहुवचनस्य वस्नसौ इत्यनेन नस् इति आदेशः भवति, बहुवचनस्य वस्नसौ। अतः एव तत्र हे दयालो नः पाहि इति तत्र नः इति श्रूयते इति भावः। एवं खलु। अग्रे किं कथयति पश्यामः। अग्ने तेजस्विन्निति मूले कथयति खलु अग्ने तेजस्विन्। अग्ने इति सम्बोधनपदं वर्तते, तेजस्विन् इत्यपि सम्बोधनपदं वर्तते। कः विशेषः अत्र पश्यामः। व्याख्याता किं कथयति। इह तेजस्विन् इति विशेषणे परे समानविभक्तिके विशेषणे परे अथवा समानाधिकरणे विशेषणे परे अग्ने इत्यस्य अविद्यमानवत्वाभावात् नाम अनेन सूत्रेण अविद्यमानवत्वस्य अभावः उच्यते। नाम अविद्यमानवद्भावः अत्र नास्ति कस्य अग्ने इत्यस्य। पदात् परत्वात् पदात् परत्वं अस्ति यस्य कस्य तेजस्विन् इत्यस्य। तेजस्विन् इत्यस्य निघात् इति भावः। नाम तेजस्विन् इत्यस्य निघात अनुदात्तस्वरो भवति इति केन? आमन्त्रितस्य च इत्यनेन इति चिन्तयामि। एवं खलु। इति भावः। एतावदुक्त्वा व्याख्याता तु अत्र स्थितः, परन्तु नाम एतद्विचारविषये स्थितः। अग्रे अग्रिमं विचारमादाय सः आरप्स्यते, परन्तु मूले केचन विचाराः इतोपि सन्ति। किमस्ति उच्यमानं? विभाषितं विशेषवचने अत्र भाष्यं बहुवचनमिति वक्ष्यामि इति। विभाषितं विशेषवचने इत्यत्र भाष्यं भाष्ये उक्तं किं? बहुवचनम् इति वक्ष्यामि इति। कः अर्थः? बहुवचनान्तं विशेष्यं समानाधिकरणे आमन्त्रिते विशेषणे परे अविद्यमानवद्वा अविद्यमानवद्वा। नाम तत्र नाम प्रकृतसूत्रं यद् वर्तते किं? नामन्त्रिते समानाधिकरणे सामान्यवचनं ततः पूर्वं सूत्रं वर्तते किं? विभाषितं विशेषवचने इति। इदं यत् सूत्रं वर्तते तद् विशेष्यवाचकं यत् सामानाधिकरणम् आमन्त्रितं भवति। एवं खलु। विशेषणवाचकं सामानाधिकरणम् आमन्त्रितं यद् भवति तस्मिन् परतः सामान्यवचनस्य आमन्त्रितस्य विकल्पेन विद्यमानवद्भावं करोति इति तस्य अर्थः। सम्यक्। अत्र भाष्यकारेण किमुक्तं? बहुवचनम् इति वक्ष्यामि। अर्थात् एतत् सूत्रविषये तत्र बहुवचनान्तता एव भवेत् इति भाष्यकारस्य कृते अभीष्टं वर्तते। किं सूत्रविषये? नामन्त्रिते बहुवचनान्तं नामन्त्रिते समानाधिकरणे सामान्यवचनस्य
ततः समानाधिकरणे विशेषणे आमन्त्रितसंज्ञके पदे परतः बहुवचनान्तविशेष्यं यत् पदं वर्तते आमन्त्रितसंज्ञकं तस्य अविद्यमानवद्भावः भवति इति अर्थः लप्स्यते। सम्यक्। इति अर्थः यदि सूत्रस्य स्यात् तर्हि कानि उदाहरणानि भविष्यन्ति? यानि भविष्यन्ति तानि अपि कथयन्नस्ति कः? ग्रन्थकारः। नाम भाष्यकारस्य इष्टिः का वर्तते तदपि कथयन्नस्ति। सूत्रकारस्य इष्टेः अनुसारं तु उदाहरणं प्रदत्तं हरे दयालो नः पाहि इति। तर्हि बहुवचनमेव यदि तर्हि भाष्यकारमते उदाहरणानि कथं सम्भवन्ति? यूयं प्रभवः देवाः शरण्याः, युष्मान् भजे वो भजे इति वा। एवं खलु। तत्र यूयं प्रभवः देवाः शरण्याः युष्मान् भजे। तर्हि अत्र पश्यन्तु, प्रभवः देवाः शरण्याः सर्वेपि एते आमन्त्रितसंज्ञकाः वर्तन्ते। परन्तु यूयम् इति एकं पदमादाय नाम एतेषाम् अविद्यमानवद्भावः कृतश्चेदपि तर्हि यूयम् इति पदम् आदाय युष्मान् इत्येतस्य विकल्पेन वस् इति आदेशः भवति। युष्मान् भजे वस् भजे इति वा। अतः वस्तुतः अस्य सूत्रस्य विषये न कथयन्नस्ति, यतोहि विकल्पः खलु। अतः इदं विभाषितं विशेषवचने इत्यस्य सूत्रस्य कृते एव इदमुच्यमानं वर्तते। तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। विभाषितं विशेषवचने इति कदाचित् स्वरादिप्रकरणेषु तत्र पठिष्यते। अतः प्रकृते बहुवचनान्ततया नाम बहुवचनान्तम् एव तत्र विशेष्यपदम् अपेक्षितं भवति। यथा प्रभवः इति विशेष्यपदं वर्तते, बहुवचनान्ततया वर्तते। अतः तत्र विकल्पेन नाम अविद्यमानवद्भावः उच्यते इति भावः। तर्हि अविद्यमानवद्भावः यत्र वर्तते तत्र वः इति आदेशः भविष्यति, यत्र नास्ति तत्र तु युष्मान् इत्येवमेव तत्र रूपं श्रोष्यते। परन्तु यूयम् इति अस्ति खलु आरम्भे। तर्हि यूयम् इत्यपि सम्बोधनतया एव स्वीकर्तुं शक्यते वा? तत्र त्वं युवामि यूयम्, यद्यपि प्रायिकम् एतेषां सम्बोधनम् अथवा अनभिधानात् सम्बोधनं न सम्भवति, परन्तु प्रकृते प्रसङ्गमादाय वक्तुं शक्यते। यदि यूयम् इत्यपि तत्र सम्बोधनत्वेन गृहीतुं शक्यं, परन्तु विशेष्यपदम् अपेक्षितं, विशेषणपदं तु नापेक्षितम्। एवं खलु। तत्र इदम् अस्ति किल, विभाषितं विशेषवचने। काशिकाकारः कथमर्थं कथयति? विभाषितं विशेषवचने। तत्र तु पाठः बहुवचनमित्यपि दृश्यते। विभाषितं विशेषवचने बहुवचनमिति तु तदेव नाम तत्र भाष्यकारस्य इष्ट्या एव अर्थः भवति। आमन्त्रितान्ते विशेषणे परे पूर्वं बहुवचनान्तम् अविद्यमानवद्वा भवति इति तत्र उच्यते। अर्थः उक्तः एव। तर्हि प्रकृते यूयम् इति अस्ति खलु। किमुक्तं नाम कौमुद्यामेव अर्थः वर्तते। आमन्त्रितान्ते विशेषणे परे पूर्वं बहुवचनान्तम् अविद्यमानवद्वा स्यात्। आं, तर्हि पूर्वं तत्र पूर्वमपि तत्र आमन्त्रितसंज्ञकः एव अपेक्षितः इति नास्ति। पूर्वं यद् वर्तते तस्य अविद्यमानवद्भावः इत्युच्यते इति भाति मम। अन्यथा यूयम् इति अस्ति खलु, तत्तु सम्बोधनत्वेन न स्वीकर्तुं शक्यते इति चिन्तयामि।
अतः प्रकृतिविकल्पेन अविद्यमानवद्भावः भवति। यस्मिन् पक्षे अविद्यमानवद्भावः अस्ति तस्मिन् पक्षे तत्र युष्मान् इत्यस्य श्रवणं भवति, यतोहि पदात् परत्वं लभ्यते। यस्मिन् पक्षे नैव सत्यं, यस्मिन् पक्षे अविद्यमानवद्भावः अस्ति तस्मिन् पक्षे तु एवं वदामः, यस्मिन् पक्षे विद्यमानवद्भावः वर्तते नाम विद्यमानानि पदानि वर्तन्ते तत्र पदात् परतः युष्मान् इत्यस्य व इति आदेशः भवति। यस्मिन् पक्षे एतानि पदानि न सन्ति तस्मिन् पक्षे युष्मान् इत्यस्य स्थाने वः इति आदेशः न स्यात्। कुतः? तत्र पदात् परकत्वाभावात् इति भावः। यदि तु पूर्वं पदानि अपि अत्र आमन्त्रितसंज्ञकान्येव अपेक्षितानि इति अस्ति तर्हि तु यूयम् इत्यपि सम्बोधनान्तमेव ग्राह्यम् इति मया चिन्त्यते। विशेषस्तु अत्र द्रष्टव्यः। व्याख्याता तु अत्र किमपि न कथयन्नस्ति। तत्त्वबोधिनीकारेण किमपि उच्यते वा न किमपि उच्यते, नाम विशेषः अत्र तथा नास्ति इति भावः। अस्तु, अस्माभिरपि अयं विचारः यथा बुद्धि ग्राह्यः तावदेव, गृहीतश्च भवतु। एवं तर्हि प्रकृते सद्यः युष्मदस्मच्छब्दविषये किञ्चित् उक्त्वा, नाम किञ्चित् न बहु किमपि उक्त्वा इदानीम् अग्रे नयन्नस्ति अस्मान् ग्रन्थकारः। प्रकरणान्तरे अथवा अस्मिन्नेव प्रकरणे कदाचित् अग्रे युष्मदस्मदशब्दविषये विशेषः यदि उच्येत तर्हि द्रक्ष्यामः। अन्यथा सद्यः तु इदानीं वयं युष्मदस्मदशब्दद्वयं पठित्वा अग्रे इदानीं सरन्तः स्मः। दकारान्तेषु च वयं स्मः इत्यपि न विस्मर्तव्यं। दकारान्ताः शब्दाः अस्माभिः तत्र वर्तन्ते पठ्यमानाः। सम्यक् तत्र कथयति अग्रे व्याख्याता। सुशोभनौ पादौ यस्य इति बहुव्रीहौ, बहुव्रीहेः विग्रहः अस्ति एषः। बहुव्रीहिस्थम् एव पदं किञ्चन दकारान्तम् अथवा बहुव्रीहिस्थः दकारान्तः शब्दः स्वीकर्तव्यः वर्तते। तस्य विग्रहस्य आरम्भः इतः कृतः वर्तते। सु अर्थात् शोभनं, शोभनार्थे सु इति स्वीकृतं वर्तते। प्रादिः अव्ययं। शोभनौ पादौ यस्य इति बहुव्रीहौ संख्या सुपूर्वस्य इति किञ्चन सूत्रं कथयति। इति पादशब्दान्त इति पादशब्द अन्त्यलोपे, नाम पादशब्दान्त्यलोपे सुपादशब्दः संख्यासुपूर्वस्य इति सूत्रम् अग्रे पठिष्यते। सम्यक्। अतः प्रकृते नाम तदेव सुपादशब्दः तत्र स्वीक्रियते। नाम संख्यासुपूर्वस्य इत्यनेन वस्तुतः बहुव्रीहि समासानन्तरं तदेव अनेकमन्यपदार्थे प्रातिपदिकसंज्ञा सुबुलुकु इत्यादिकं सर्वं कृत्वा किम् अवशिष्टं, नाम शब्दः कः लब्धः? अकारान्तत्वेन शब्दः खलु लब्धः। सुपाद, तत्रापि यः अकारः तस्य अकारस्य संख्यासुपूर्वस्य इत्यनेन लोपः कृतः। सुपाद् इति लभ्यते। तस्य सुटिरूपाण्याः सुटिपरतः, परन्तु ततः पूर्वं मूले काचित् एका पङ्क्तिः मया त्यक्ता प्रमादवशात्। किमुक्तम्? इह अन्वादेशेऽपि वैकल्पिकाः आदेशाः क्षन्तव्यः क्षन्तव्यः क्षन्तव्यः। तद् यदा अग्रे पृष्ठे दृष्टवान्, अग्रे पृष्ठं कृत्वा यदा दृष्टवान् तदा ज्ञातम्, ओह् अग्रे उपरि तु काचित् भिन्नैव पङ्क्तिः दृश्यते। नाम इह अन्वादेशेऽपि वैकल्पिकाः आदेशाः। इह नाम क्व? प्रकृते विभाषितं विशेषवचने इत्यत्र यः विकल्पेन अस्माभिः विचारः कृतः खलु। अतः अन्वादेशे सत्यपि एते विचाराः अत्र प्रवर्तन्ते। कुतः? वार्तिकं पठितमस्ति खलु पूर्वं।
विकल्पविधायकं तु तन्नासीत्, परन्तु सपूर्वायाः प्रथमाया विभाषा इत्यत्र विभाषा खलु पठिता। किं तत्र विद्यमानपूर्वात् प्रथमान्तात् परयोः अनयोः अन्वादेशेऽपि एते आदेशाः स्युः, नाम अन्वादेशेऽपि एते आदेशाः भवन्तु इति एतदर्थं खलु अत्र एतेषाम् आदेशानां विशेषेण विधानं कृतं वर्तते इति भावः। किञ्च वार्तिकमपि पूर्वं पठितम्, एते वान्नावादयः आदेशः अनन्वादेशे वा वक्तव्यः, अनन्वादेशे तत्र, परन्तु प्रकृते तु अन्वादेशे अपि विकल्पेन प्रवर्तन्ते इति भावः। अस्तु, अयं प्राक्तनः विषयः सम्पन्नः। अग्रे आगच्छामः। क्व चर्चा तर्हि आरब्धः वर्तते? पादशब्दविषये। सुशोभनोपादौ यस्येति बहुव्रीहौ संख्यासु पूर्वस्येति पादशब्दस्य इति पादशब्दान्त्यलोपे सुपादशब्दः दकारान्तः सिद्ध्यति। ततः कथयति तस्य सुटिरूपाण्याः, नाम सुटिपरतः तस्य रूपाणि कथयति। कः? ग्रन्थकारः। सुपादित्यादिना मूले पश्यन्तु, सुपात्, सुपाद्, सुपादौ, सुपादः, सुपादं, सुपादौ इति, एवं खलु। तत्र प्रथमाविभक्तेः एकवचने सुपाद् इति दकारान्तः खलु शब्दः, यतोहि इतोपि दकारान्ताः एव अस्माभिः पठ्यमानाः वर्तन्ते हलन्तपुल्लिङ्गेषु। सम्यक्, तर्हि तत्र सुप्रत्ययः हल्ङ्यादिना सोर्लोपः, ततः दकारः यः वर्तते तस्य वावसाने इत्यनेन विकल्पेन चर्तुं खलु भवति। सुपात्, सुपाद् इति रूपद्वयं सिद्ध्यति खलु। रामात्, रामाद् इति यथा तथा। वस्तुतः अत्र सुपाद् इति भवति, तस्य चर्त्वम् आदौ विधीयते, एवं खलु। सुपात् इति आगच्छति, तस्य जष्ट्वं सुपाद् इति आगच्छति, तदनन्तरं तत्र विकल्पेन चर्त्वं वावसाने इत्यनेन, अतः सुपात्, सुपाद् इति रूपद्वयं लभ्यते। इत्येवं रीत्या अत्र प्रक्रिया इति चिन्तयामि। दोषश्चेत् परिष्करणीयः भवद्भिः सुधीभिः श्रोतृभिः। अस्तु, द्विवचने क्लेशः नास्ति। औ इति अस्ति, सुपादौ, बहुवचने सुपादः, द्वितीय एकवचने सुपादं, द्विवचने सुपादौ, तावदेव। कथयति व्याख्याता, शशिविशेषमाह, नाम शस्परतः यदा भवति तदा तत्र कश्चन विशेषः वर्तते। शशि वा शसादौ वा इति तु द्रष्टव्यम्। शशि एव विशेषः वा अथवा तदितर अजादिविभक्तयः याः अन्याः वर्तन्ते तास्वपि सः विशेषः भविष्यति वा इति ज्ञास्यते। प्रायः अस्ति, तथापि पश्यामः। सूत्रम् अस्ति, किमस्ति? पादः पत् इत्यस्ति, एवं खलु। तत्र पादः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। पत्, पत् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य द्वे पदे सूत्रे अस्मिन् स्तः। सम्यक्। व्याख्याता कथयति, भस्य अङ्गस्य इति च अधिकृतं पाद इत्यनेन विशेष्यते। भस्य इत्यस्य अधिकारः वर्तते, अङ्गस्य इत्यस्यापि अधिकारः वर्तते। तच्च केन? पाद इत्यनेन विशेष्यते। तदन्तविधिः तदाह पाच्छब्दान्तमिति मूले द्रष्टव्यं, सूत्रार्थः द्रष्टव्यः। पाच्छब्दान्तं यदङ्गम्, अङ्गं किं भवति इति वयं जानीमः। भम्, कीदृशम् अङ्गम् अपेक्षितं? भम्, अर्थात् भसंज्ञकम् अपेक्षितं। तदवयवस्य पाच्छब्दस्य पदादेशः स्यात्। व्याख्याता कथयति, पाच्छब्दस्य नाम पाच्छब्दान्तस्य विधीयमानोऽपि पदादेशः निर्दिश्यमानस्य आदेशाः भवन्ति इति पादशब्दस्य एव सर्वादेशः भवति, न तु तदन्तस्य इति भावः।
पात् शब्दस्य इति विशेषेण कुतः उक्तं मूले सूत्रार्थे निर्दिश्यमानस्य आदेशाः भवन्ति। सा च परिभाषा अस्माभिः पूर्वं पठिता वर्तते। एवं खलु। अतः सुपाद इति शब्दः अस्ति चेत् सुपाद इत्यत्रापि निर्दिष्टः यः पादः पद इत्यनेन पाद इति तस्य स्थाने एव पद इति आदेशः इति भावः। परन्तु भसंज्ञा अपेक्षिता। सा च सर्वनामस्थाने प्रत्यये परतः न सम्भवति। अतः शसादिषु एव तत्र विशेषः वक्तव्य इति कृत्वा अधुनैव तत्र पादः पदे सूत्रम् आगत्य उक्तं। सम्यक्। तर्हि तत्र सुपदः नाम सुपादशब्दः शस् विभक्तिः तस्य अस् अवशिष्यते। सुपद अस् सुपदस् सस्य ऋत्वविसर्गे सति सुपदः इति प्रयोगः सिद्धः भवति। तृतीया विभक्तेः एकवचनस्य रूपं दत्तं मूले सुपदा। सुपाद ता सुपाद आ पादः पद इत्यनेन पाद इत्यस्य स्थाने पदादेशः सुपद आ सुपदा इति सिद्ध्यति। तृतीया विभक्तेः द्विवचनस्य रूपं दत्तं सुपाद्भ्याम्। अत्र भं नास्ति। सुपाद इत्यस्य भसंज्ञा नास्ति। अतः पदादेशोऽपि न भवति। पाद इति तथैव तिष्ठति। सुपाद्भ्यां सुपाद्भ्याम् अर्थात् सुपाद इत्यत्र भ्याम् इति योजयामः सुपाद्भ्याम् इति सिद्ध्यति इत्यर्थः। अग्रे मूले उक्तम् इत्यादि। व्याख्याता तत्र इङ्गितं करोति इत्यादीति। एवं खलु। तर्हि तृतीया बहुवचने सुपाद्भिः। चतुर्थी एकवचने भसंज्ञा अस्ति। अतः पदादेशः भविष्यति सुपदे। द्विवचने सुपाद्भ्याम् सुपाद्भ्यः बहुवचने। पञ्चमी विभक्तेः एकवचनस्य रूपं दत्तं व्याख्यात्रा सुपदः। द्विवचने सुपाद्भ्यां बहुवचने सुपाद्भ्यः। षष्ठी एकवचनस्यापि रूपं दत्तं किं सुपदः। द्विवचने भसंज्ञा अस्ति। अतः पदादेशः भविष्यति सुपदोः। अतः तदपि रूपं दत्तं व्याख्यात्रा। बहुवचने आम् अस्ति अजादिः वर्तते। अतः भसंज्ञा भवति इति कृत्वा सुपदां पदादेशः भविष्यत्येव। एवं खलु। सप्तमी विभक्तेः एकवचनस्य रूपं दत्तं सुपदि। तत्रापि अजादिः विभक्तिः परतः वर्तते। अतः सुपदि इति सिद्ध्यति। ततः द्विवचने सुपदोः पूर्ववत्। बहुवचने सुपात्सु। अत्र पदादेशः नास्ति यतोहि भसंज्ञा नास्ति सुपादित्यस्य। तत्र दकारस्य खरिच इत्यनेन चर्त्वे सति सुपात्सु इति रूपं च सिद्धं भवति। सम्यक्। सम्बोधनं नोक्तं खलु। हे सुपात् हे सुपाद हे सुपादौ हे सुपादः इति सम्बोधने अपि रूपाणि अत्र ज्ञेयानि। प्रथमावदेव सम्बोधनप्रथमा अपि नास्ति विशेषः। अतः नोक्तं मूले वा व्याख्यायां वा। सम्यक्। इति कथयति किम् इति दान्ताः। मूले अपि उक्तम् इति दान्ताः नाम दकारान्ताः शब्दाः एतावता सम्पन्नाः भवन्ति। तर्हि महती काचित् यात्रा तत्र अस्माभिः येषु दकारान्तेषु शब्देषु कृता इति भवन्तः जानन्ति एव। तत्रापि यदि भवन्तः स्मरेयुः तर्हि आम् त्यद् इति शब्दादारभ्य तदोस्ससावनन्त्ययोः इति सूत्रं तत्र पठितमासीत्। ततः तद् एतद् इत्यादीनां सर्वेषां शब्दानां पठनं कृत्वा विस्तरेण युष्मदस्मद् इति शब्दानां विषये अपि पठित्वा सुपाद् इति शब्दं यावत् महती काचित् व्यवस्था तत्र दकारान्तेषु अस्माभिः अत्र पठिता। एवञ्च हलन्तपुल्लिङ्गप्रपञ्चने अस्मिन् दकारान्तः शब्दाः सम्पन्नतां गताः। अधुना तावत्
अग्रे किम् उच्यते तत् पश्यामः। कथयति व्याख्याता। अथ थकारान्ताः निरूप्यन्ते। यतोहि तत्र जबगडदश दकारः तदनन्तरं हयवरटलणयमगणनं झमैङ्गहाडः दश जबगडदश ख फ छ ठ थ। तत्र खकारान्ताः वा फकारान्ताः वा छकारान्ताः वा ठकारान्ताः वा तेषु शब्दाः स्युः अपि चेत् विरलाः एव स्युः। तत्र नूतना च व्यवस्था कापि नास्ति। इतः पूर्वं पठिता शब्दानुशासनव्यवस्था काचित् यापि पठिता तस्याः एव व्यवस्थायाः तत्र प्रवृत्तिः भविष्यति। विशेषः तत्र यः कोऽपि नास्ति। अतः साक्षात् यत्र यत्किञ्चित् विशेषः अस्ति तमेव शब्दं गृहीतवान् प्रत्याहारसूत्रवर्णक्रमानुरोधेन, स च थकारः। अत एव तत्र व्याख्याता कथयति अथ थकारान्ताः निरूप्यन्ते अग्निमदिति। तत्र मूले उक्तं खलु अग्निं मन्थति इति। अग्निमत् अग्निमद् रूपद्वयं प्रथमाविभक्तेः एकवचने साधितं वर्तते। रूपद्वयम् एवं किल। अतः तत्र किं कथयति चेत् मन्थविलोडने इति भ्वादौ अग्निं मन्थति इति खलु विग्रहः कृतः वर्तते। यः अग्निं मन्थति सः अग्निमत् अथवा अग्निमद् भवति। कथयति मन्थविलोडने इति क्रयादौ, नाम आदौ एकं धातुं परिचाययति। मन्थविलोडने इति भ्वादौ, नाम भ्वादिगणे अपि अयं धातुः वर्तते। मन्थविलोडने इति क्रयादौ, नाम क्रयादौ अपि वर्तते। मन्थति इत्यादीनि रूपाणि अपि भवन्ति। मन्थति, मन्थतः, मन्थन्ति। किञ्च मथ्नाति, मथ्नीतः इत्यादीनि अपि रूपाणि भवन्ति। कथयति उभाभ्यां क्विपि, नाम कर्तृर्थे तत्र क्विप् प्रत्ययः भवति, अथवा भिन्नार्थे अपि भवितुमर्हति। तद् द्रष्टव्यं। कर्तृर्थे एव प्रसिद्धिः। विस्तरेण तु कृतां ज्ञानं कृदन्तप्रकरणे भविष्यति। अस्तु। उभाभ्यामपि क्विपि अनिदिताम् इति न लोपे। एवं खलु सूत्रम् अचिरेण पठिष्यते अग्रे। अनिदितां हल उपधायाः ज्ञिति इति। नाम मन्थ इति धातोः क्विप् प्रत्ययः भवति। अनिदिताम् इत्यनेन लोपः भवति। नाम नकारः अग्निमन्थ इत्यत्र यः नकारः श्रूयते तस्य लोपः भवति। अग्निमथ इति रूपं तत्र लभ्यते। रूपं नाम मूलशब्दः तत्र सिद्धः भवति। प्रातिपदिकं सिद्धं भवति। कुतः? कृदन्तत्वमस्य वर्तते। अतः कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वं लभ्यते। कथयति अग्निमथ इति थकारान्तशब्दः खलु लब्धः। अतः कथयति किं? ततः सुबुत्पत्तिः। अग्निमथ सु। कथयति सौ जस्तु चर्त्वे इति भावः। सुप्रत्ययः परतः भवति। अतः जस्तुं जस्त्वात् तत्र थकारस्य स्थाने कः आगच्छति? दकारः खलु। झलाञ्जषोन्ते इत्यनेन दकारः एव किल आगच्छेत्। तद्वर्गीयः। चर्त्वे नाम तद् चर्त्वं भवति विकल्पेन वावसाने इत्यनेन। अतः रूपद्वयं लभ्यते। किम्? अग्निमत् अग्निमद् इत्येवं रीत्या रूपद्वयमत्र लभ्यते। अस्य शब्दस्य तत्रापि थकारान्तस्य यानि अन्यानि रूपाणि भवन्ति तानि रूपाणि वयम् अग्रिमे पाठे साधयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयं 57 पाठः सम्पन्नतां गतः।
अग्रिमे पाठे अग्निमथिति थकारान्तं स्वीकृत्य पुनः पठामः, पुनः मिलामः। सर्वेभ्यः श्रोतृभ्यः नमः।